नहने नहने कृते दिव लो लो दिवो कीलो वततः पृथिव्यां हद्युद्दितः तेन सहस्रकाण्डेन दिशन्तगुं शोचयामसि दिशन्मे बहु शोचदो ओषधे मोहगुं शुचं यज्ञ नमस्ते यज्ञ नमो नमश्चदे यज्ञ शिवेन मे सन्दिष्टस्व स्योनेन मे सन्दिष्टस्व सुबोधेन मे सन्दिष्टस्व ब्रह्मवर्चसन मे सन्दिष्टस्व यज्ञ मनो सन्दिष्टस्व उपते यज्ञ नमः उपते नमः उपते नमः त्रिपले क्रियमाणानां योन्यङ्गो अवशिष्यते रक्षसागं भागधेयम् आभस्तप्रवहदादितः उलोकले मुसले यच्च सूर्भ आदिश्लेषदृशदि यत्कपाले अवावृषो विवृषो संयजामि विश्वे देवा हविरिदं जुषन्तां यज्ञेया प्रभुष विवृष सन्दिवह्निः अग्नौ ता सर्वस्विष्टा सुहृदा जुहोमि उद्यन्नत्यमित्रमः सबध्नान् मे अनीनशः दिवेदा विद्युता च हीं विम्रोचनन्नतरान् कृते उद्यन्नत्य विनोपज पिता पुत्रेभ्यो यथा दीर्घायुध्वश्च हेशिषे यस्य नो देहि सूर्य उद्यन्नत्यमित्रमः आरोहन्नुत्तरां दिवां हृद्रोगं मम सूर्य हरिमानं च नाशय सुखेषु मे हरिमानं रोमपारोपनाकासु दत्मसि हतो हारिद्र वेषु मे हरिमानं विदत्मसि उदकादयमादित्यः वस्वेन सकसा सह विसन्तं मम रन्दयन् यो अहं द्विषतो रथं यो न सददा दशावदः यच्च न सबद सबाद उषा च तस्मै निमृच्छ सर्वं प्राणगुं समूहतां यो न सपत्नो यो रणः वक्तोः भेदासदि देवाः यद्मस्त्येव प्रक्षायतः मादस्योचे सकिञ्चन अवसृष्ट पराबद सरो ब्रह्मसगुंसितः गच्छन्मित्रान् प्रविशमैषाकं जनोच्छमनोचसः सक्षेदं पश्य विदर्दरीतं पश्य नाकेदं पश्य प्रमदे पनिष्ठा हृदं वर्षिष्ठम् अमृतायान्याहुः सूर्यो वरिष्ठो गृह अक्षभिरिव विभाति देवपुत्रे दीक्षासि तपसो योनिः तपोसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षत्रमस्मृतस्य योनिः हृदमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा विश्वस्य भुवनश्चाधिपत्नीं सर्वे कामा यजमानस्य सन्तो पादं प्राणं मनसान् भारवमहे प्रजापतिं च भुवनस्य गोपाः सनो मृत्योस्थित्रायतां पाद्वागुं हसः जोगजीवाजरामसीमहि इन्द्रं साक्वर गायत्रीं प्रवद्ये तां देयुनज्मि इन्द्रसाक्वर दुष्टवं प्रवद्ये तां देयुनज्मि ऐन्द्रसागर पंक्तिं रज प्रवद्ये तां देयुनज्मि ऐन्द्रसागर दुष्टवं प्रवद्ये तां देयुनज्मि इन्द्रसाक्वर पंक्तिं प्रवद्ये तां देयुनज्मि इन्द्रसाक्वर अहं